नमः स्वाहा। हस्तौ प्रक्षाल्य गोविंदाय नमो नमः। अथ देवी ध्यानम। हाथ में पुष्प लेकर के भगवती लक्ष्मी का ध्यान करना है। हरि ओम। सिंदूरारुण विग्रहां त्रिनयनां मालिक्यमौलिस्फुरत् तारानायकशेखरां स्मितमुखीमापीन भक्षोरुहां पाणिभ्यामलिपूर्णरत्नचषकं रक्तोत्पलं बिभ्रतीं सौम्यां रत्नघटस्थरक्तचरणां ध्यायेत् परामम्बिकां ध्यायेत् पराम् अम्बिकाम्। ॐ भूर्भुवस्सुवः भगवत्यै नमः। ध्यायेत् ध्यानार्थे पुष्पं समर्पयामि। भगवती के चरणों में पुष्प अर्पण कर दीजिए। अथा आवाहनम। हाथ जोड़ करके भगवती का आवाहन करना है। आवाहन का अर्थ होता है बुलाना है। हरि ओम। सहस्रशीरिखा पुरुषः सहस्राक्षः सहस्रपात स भूमिगुं सर्वतः स्मृतवात तिष्ठदशाङ्गुलम्। ओम भूर्भुवस्सुवः भगवत्यै नमः। आवाहनम समर्पयामि। आसनम। भगवती को बैठने के लिए पुष्प का आसन देना है। हरि ओम। पुरुषे वेदगुं सर्वंतर्भूतं यच्च भाव्यम् उतामृततुष्येषानो जदन्येनातिरोहति। ओम भूर्भुवस्सुवः भगवत्यै नमः। आसनार्थे पुष्पम समर्पयामि। पुष्प भगवती के चरणों में चढ़ा दीजिए। आसनम समर्पयामि। पादयोः पाद्यम निवेदयामि। एक लोटा जल ले लीजिए और भगवती के चरण कमलों को धुलाना है। बाल्टी को अपने से पीछे रख लीजिए। आप जहाँ बाल्टी है वहाँ आ जाइए। हरि ओम। ओम एतावानस्य महिमा तो जायांश पूरुषः पादोस्य विश्वा भूतानि त्रिपादस्यामृतं दिवि। ओम भूर्भुवस्सुवः भगवत्यै नमः। उमादेव्यै नमः। पादयोः पाद्यं समर्पयामि। हस्तयोः अर्घ्यम। भगवती के चरण कमलों को धुलाने के बाद अब भगवती के हाथ धुलाना है। आप इधर के दो हाथ धुला दीजिए, आप इधर के दो हाथ धुला दीजिए। चलिए हाथों को स्नान करवाइए। हरि ओम। मातृपादूर्ध्वोदयत् पुरुषः पादोषेहा भवत् पुनः ततो विक्रामत्सासनान सने अभि। ओम भूर्भुवः स्वः। हस्तयोः अर्घ्यं समर्पयामि। मुखे आचमनीयम्। अब एक एक लोटा जल और ले लीजिए और भगवती का मुखमंडल का स्नान करवाइए। हरि ओम। तस्माद् ज्ञात सर्वहुतः संभृतं बृहदाज्यं वसुस्सांशग्रे वायव्यानारण्याग्राम्याश्च जय। ओम भूर्भुवस्सुवः भगवत्यै नमः। अंबिका देव्यै नमः। मुखे आचमनीयं समर्पयामि। सर्वांगेषु जल स्नानम। जल से स्नान करवा दीजिए। सभी अंगों का स्नान करवाना है। हरि ओम। तस्माद् ज्ञात सर्वहुतः संभृतं बृहदाज्यं वसुंसांशग्रे वायव्यानारण्याग्राम्याश्च जय। गंगा सरस्वती रेव पयोष्णी नर्मदा जले स्नापितोष्मया देव ह्यतः शांतिं कुरुष्व मे। ओम भूर्भुवः स्वः भगवत्यै नमः। अंबिका देव्यै नमः। जल स्नानं समर्पयामि। स्नानशालायां मध्ये पयः स्नानम। अब भगवती को दूध से स्नान करवाना है और भगवती का कोई भी मंत्र आपको याद हो या कोई भी नाम याद हो या कोई भी स्तुति आपको याद हो तो आप जपते रहिएगा। और कोई भी स्तुति आदि ना याद हो तो फिर जो है माता जी का कोई भी नाम हो, महालक्ष्मी या महादेवी महासरस्वती, आप उसका जप करते रहिएगा और स्नान करवाते रहिएगा। हरि ओम। पयः पृथिव्यां पयो खधिखुपयोद्व्यन्तरिक्षे पयोधाः पयस्वतीः प्रदिशः सन्तु मह्यम्। ओम भूर्भुवः स्वः। लोटा जो है मूर्ति में स्पर्श ना हो, ऐसा दूर से ही है ना। ओम पयः स्नानान्ते शुद्ध जल स्नानम। जल से स्नान करवाइए।
हरिः ओम शुद्धबालः सर्वशुद्धबालो मणिबालस्ताश्विनः श्वेतः श्वेताक्षोरुणस्ते रुद्राय पशुपतये कर्णाजाम अवलिप्ता रौद्रा नभोरूपाः पार्जन्याः शुद्धजलस्नानं समर्पयामि शुद्धजलस्नानान्ते अथ दधि स्नानम दही से स्नान करवाना है। हरि ओम एक लोग स्नान करवाइए और एक लोग दही का लेप कीजिएगा भगवती के ऊपर। हरि ओम दधिक्रावणो अकारिखंजिष्णोरस्वस्यवादिनः सुरभिनो मुखाकरत् प्रण आयुघुंखितारिखत ओम भूर्भुवः स्वः भगवत्यै नमः दधि स्नानं समर्पयामि दधि स्नानान्ते शुद्ध जल स्नानम शुद्ध जल से स्नान करवाइए। हरि ओम जो वाह शिवतमो रसस्य वाजयते हनः उषतीरिव मातरः घी से स्नान करवाएंगे। हरि ओम ओम घृतं मिमिक्षे घृतं शजो निर्घृते श्रितो घृतं वस्य धाम अनुखवधमावः मादय स्वस्वाहा कृतं वृषभ वक्षि हव्यम ओम भूर्भुवः स्वः भगवत्यै नमः अंबिकादेव्यै नमः घृतस्नानं समर्पयामि घृतस्नानान्ते शुद्ध जल स्नानम शुद्ध जल से स्नान करवा दीजिए। ओम जो वाह शिवतमो रसस्य भाजयते हनः उषतीरिव मातरः भगवत्यै नमः शुद्ध जल स्नानं समर्पयामि शुद्ध जल स्नानान्ते अथ मधु स्नानम मधु से स्नान करवाइए। हरि ओम मधुबातारितायते मधुक्षरन्ति छन्दवः मद्वीर्णः सन्तोषधेः मधुनक्तमुतो खसो मधुमत्पार्थिवरजः मधुज्योरस्तुनः पिता मधुमान्नो वनस्पतिर्मधुमाम् अस्तु सूर्यः मधुर्गावो भवन्तु नः। ओम भूर्भुवः स्वः भगवत्यै नमः मधु स्नानं समर्पयामि मधु स्नानान्ते शुद्ध जल स्नानम शुद्ध जल से स्नान करवा दीजिए। हरि ओम तस्मा अरंगमावोषयाय जिन्वता आभोजनयताचनः ओम भूर्भुवः स्वः भगवत्यै नमः शुद्ध जल स्नानं समर्पयामि शुद्ध जल स्नानान्ते अथ शर्करा स्नानम शर्करा से स्नान करवाना है। ओम अपागुण समुद्भय सगुण सूर्ये संतगुण समाहितं अपागुण सस्यजो रसस्तंभो गृह्णामुत्तममुपयाम गृहीतोऽसीन्द्राय त्वाजुष्टं गृह्णाम्ये खते जो निरिन्द्राय त्वाजुष्टतमम्। ओम भूर्भुवः स्वः भगवत्यै नमः शर्करा स्नानं समर्पयामि शर्करा स्नानान्ते शुद्ध जल स्नानम जल से स्नान करवा दीजिए प्रभु। हरि ओम सन्नो देवी रविष्टया आपो भवन्तु पीतये जोरविस्रवन्तु नः। ओम भूर्भुवः स्वः भगवत्यै नमः अंबिका देव्यै नमः शुद्ध जल स्नानं समर्पयामि शुद्ध जल स्नानान्ते अथ पंचामृत स्नानम पंचामृत से स्नान करवाना है। माताओं को भी थोड़ा आगे कीजिए, ये तो बेचारी पीछे ही है। हाँ हरि ओम पंच नद्यः सरस्वतीमपि स्रोतसः सरस्वती पंचदासो देते भवत्सहित पंचामृतं मया नीतं पयोदधिकृतं मधु शर्कराजसमायुक्तं स्नानार्थं प्रतिगृह्यताम्। भूर्भुवः स्वः भगवत्यै नमः अंबिकादेव्यै नमः पंचामृत स्नानं समर्पयामि पंचामृत स्नानान्ते शुद्ध जल स्नानम जल से स्नान करवाइए माता जी को। ओम स्योना पृथ्वीनो भवानक्षरा निवेशने दक्षानः सर्वसप्रताः ओम भूर्भुवः स्वः भगवत्यै नमः अंबिकायै नमः शुद्ध जल स्नानं समर्पयामि शुद्ध जल स्नानान्ते अथ गन्धोदक स्नानम
चंदन मिले हुए जल से भगवती को स्नान करवाना है। हरि ओम अखनस्वामिन्दस्तां बृहस्पति त्वामोघदे सोमो राजा लक्ष्मादमुच्यत स्नानं समर्पयामि भगवते नमः देवी नमः स्नानान्ते समर्पयामि स्नानं जल से स्नान करवा दीजिए। शुद्ध जल स्नानान्ते अथ सुगंधित तैल स्नानम ओम त्र्यंबकं यजामहे सुगन्धिं पुष्टिवर्धनं उर्वारुकमिव बन्धना मृत्योर्मुक्षीयमामृतात् ओम भूर्भुवस्सुः भगवत्यै नमः। सुगन्धित तैलस्नानं समर्पयामि सुगन्धित तैलस्नानान्ते अद्भुत स्नानं शुद्ध जल से स्नान करवा दीजिए। शुद्ध जल स्नानान्ते अथ उद्वर्तन स्नानं गुलाब जल से भगवती का स्नान करवाइए। हरि ओम अग्निं सुनाते अग्निंसः प्रचलां परुका परोः गन्धस्ते सोमुदमदारसो अच्युतः। ओम भूर्भुवस्सुः भगवत्यै नमः अंबिकादेव्यै नमः। उद्वर्तन स्नानं समर्पयामि उद्वर्तन स्नानान्ते शुद्ध स्नानं समर्पयामि शुद्ध जल स्नानान्ते। स्नानशालायां मध्ये पंचोपचारैः संपूज्य भगवती को चंदन चावल पुष्पार्पण कर दीजिए, चढ़ा दीजिए। पैरों में चढ़ाइए ऊपर। हाँ, ये हुई ना बात। ओम भूर्भुवः स्वः उत्तर पूजनार्थे गंधाक्षत पुष्पाणि समर्पयामि नमस्करोमि इत्यादि पंचोपचारैः संपूज्य अथाभिषेकम। हाथ में श्रृंगी ले लीजिए और भगवती का नाम जप करते हुए अब भगवती का अभिषेक करेंगे। ह्रीं हिरण्यवर्णां हरिणीं सुवर्णारजतस्रजां चंद्रां हिरण्मयीं लक्ष्मीं जातवेदो मावः तां मावः जातवेदो लक्ष्मीमुपगामिनीं यस्यां हिरण्यविन्देयं गामस्वं पुरुषानहं तस्वपूर्वामृतमध्यामस्तेनादप्रबोधिनीं श्रियं देवीमुपहवये श्रीर्मा देवी दुष्टां कांसोऽस्मितां हिरण्यप्राकारां आर्द्रां ज्वलन्तीं तप्तां तर्पयन्तीं परमेश्वरां पद्मवर्णां तामिहोपहवये श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवी दुष्टां उदारां तां पद्मिनीं शरणमहं प्रपद्ये लक्ष्मीर्मिनिसरां तां मृणे आदित्यवर्णे तपसोऽधियातो वनस्पतिश्च वृक्षोऽतविल्वः यस्य फलानि तपसानन्दन्तो मायान्त्राय स्वाय लक्ष्मी उपैत्वां देवसखा कीर्तिश्च मणिनाशः प्रादुर्भूतो राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे शुद्धिभाषां लां ज्येष्ठां अलक्ष्मीं नाशयाम्यहं न भवतीं समृद्धिं च सर्वान्ननु मे गृहात् गन्धद्वारां दुराधर्षां नित्यपुष्टां करिष्णीं ईश्वरीं सर्वभूतानां तामिहोपहवये श्रियं मनसा काममाकुतिं वाचा सत्यमसीमहि पशूनां रोगमन्यस्य मैत्री श्रेतां वशः कर्दमेन प्रजा भूता मयि सम्भवपर्दमा श्रियं वासमे कुले मातरं पद्ममालिनीम् आपाश्रयन्त्रश्निग्धानि चिक्लितवस्मे गृहे निचदेवी मातरं श्रियं वासमे कुले आर्द्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो मावः तां मावः जातवेदो लक्ष्मीमुपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्यो स्वान्विन्देयं पुरुषानहं या चे प्रेतो भूत्वा जुह्यादाजमन्वहं पञ्चदशर्चञ्च श्रीकामः सततं जपेत् श्रीकामः सततं जपेत्। ओम सर्वे वै देवा देवीमपतस्तुः आसित्वं महादेवी दिशा ब्रवीत् अहं ब्रह्मस्वरूपिणी मत्तः प्रकृतपुरुषात्मकं जगत् शून्यं च अहमानन्दानानन्दो अहं विज्ञाने अहं ब्रह्मा ब्रह्मणे वेदितव्ये अहं पंचभूतानि अहमखिलं जगत् वेदोऽहं विद्याहम् अजाहम् अधश्चोर्ध्वं त्रियक्ताहम् अहं रुद्रे भृगुशुभिश्चरामि अहमादित्यर्तुस्वरेवैः अहमित्रावरणा भुवो विभर्मि अहमिन्द्राग्नि अहमश्विना भुवो अहं सोमं तुष्टारं पूषणं भगं दधामि ब्रह्माणमथ प्रजापतिं धरामि अहं ददां द्रविणं भवस्मदे सुप्रावेदमानाय सुमते अहं राशि संगमनी वसुना चिगतसे प्रथमा यज्ञानाम् अहं सुभेपधर्मस्य मूर्धन् मम योनिनः सन्ताः समुद्रे या एवं वेद सा दैवीं सम्पन्माप्नोति ते देवा ब्रुवन् नमो देव्यै महादेव्यै शिवायै सततं नमः नमः प्रकृत्यै भद्रायै नियता प्रणता स्मतां
तामग्निमरणां तपसा ज्वलन्तीं वैरोचनीं कर्मफले सुजुष्टां दुर्गां देवीं शरणं प्रपद्यामहे सुरान्नासैत्रेते नमः। देवीं वाचमजन्यन्त देवास्तां स्वरूपाः पशवो वदन्ति सहनो मन्द्रे स्मूर्जं दुहाना धेनुर्वाक्स्मानपसृष्टिरयतु कालात्रीं ब्रह्मसुतां वैष्णवीं स्कन्दमातरं सरस्वतीमदितिं दक्षुरीतनं नमामः पावनां शिवां महालक्ष्मी च विद्महे सर्वशक्त्यै च धीमहि तन्नो देवी प्रचोदयात्। अदितिर्यः जनिष्ठा रक्षया दुहिता तव तां देवान् वजायन्तः भद्रामृतबन्धवा कामो योनिः कमला वज्रपाणिर्गुहा सा मातरिश्वरुन्द्रः पुनर्गुहा सकला मायया च पुरुच्चै सा विश्वमाता दिविद्योमा एषात्मशक्ते एषा विश्वमोहिनी पाशाङ्कुशधनुर्बाणधरा एषा श्रीमहाविद्या या एवं वेद सा शोकं तरति। नमस्ते भगवती मातरस्मान् पायितर्वतः सैषाष्टौ वसवः सैषैकादशरुद्राः सैषा द्वादशादित्याः सैषा विश्वे देवाः सोमपाश्च सैषायातधानः सुरा रक्षान्दिवसा च यक्षाः सिद्धाः सैषा सत्वरजस्तमांसि सैषा ब्रह्म विष्णुरुद्ररूपिणी सैषा प्रजापतीन्द्रमनवः सैषा ग्रह नक्षत्र ज्योतिंसि कलाकाशादिकालरूपिणी पापापहारिणीं देवीं भक्तिमुक्तिप्रदायिनीं अनन्तां विजयां सिद्धां शरण्यां शिवरां शिवां वीरैकारसंयुक्तं वीर्योत्तरसमन्वितम् अर्धेन्दुलशरं देव्या बीजं सर्वार्थसाधकम् एवमेकाक्षरं ब्रह्माति असद्चेतसा ध्यायन्ति परमानन्दा मया ज्ञानं पुराशयः वाङ्माया ब्रह्मसूत्रस्मात् षष्ठं वक्त्रसमन्वितं सूर्यवां श्रोत्रबिन्दौ संयुक्तश्च तृतीयकः नारायणेन संमिश्रो वायुस्ताधरितः विच्चेन वारणपूर्णः स्यान्महदानन्ददायकः हृत्पुण्डरीकमध्यस्थां प्रातः सुरेशमप्रभाम् आशाङ्कुशधरां सौम्यां वरदाभयहस्तां त्रिनेत्रां रक्तवसनां भक्तिकामधुगां भजे नमामि तां महादेवीं महाभयविनाशिनीं महादुर्गप्रशमनीं महाकारुण्यरूपिणीं यस्याः स्वरूपं ब्रह्मादयो न जानन्ति तस्मादुच्यते ज्ञेया यस्यान्तो न लभ्यते तस्मादुच्यते अनन्ता यस्या लक्ष्यं नोपलक्ष्यते तस्मादुच्यते लक्ष्या यस्या जननं नोपलभ्यते तस्मादुच्यते अजा एकैव सर्वत्र वर्तते तस्मादुच्यते एका एकैव विश्वरूपिणी तस्मादुच्यते अनेका अतएव उच्यते ज्ञेयानन्ता लक्ष्यादेकानेकेति मन्त्राणां मातृका देवी शब्दानां ज्ञानरूपिणी ज्ञानानां चिन्मयातीता शून्यानां शून्यसाक्षिणी यस्याः प्रतरं नास्ति सैषा दुर्गा प्रकृतिता तां दुर्गां दुर्गमां देवीं दुराचारविघातिनीं नमामि भवभीतोऽहं संसारारणतारिणीम् इदमथर्वशीर्षं यो धीते पञ्चाक्षरशीर्षजपफलमाप्नोति इदमथर्वशीर्षम् अज्ञात्वा योऽर्चां स्थापयति शतलक्षं मृतप्तापि सोऽर्चासिद्धिं निन्दति शतमष्टोत्तरं चास्य पुरस्सरे अवधिस्मृतः दशवारं पठेद्यस्तु सद्यः पापे प्रमुच्यते महादुर्गाणतरति महादेव्याः प्रसादतः सायमधियानो दिवसकृतं पापं नाशयति रातर्धियानो रातिकृतं पापं नाशयति सायं प्रातः पीञ्जानो पापो भवति इषेते त्रयसन्न्यायां दप्ता वाक्सिद्धिर्भवति नूतनायां प्रतिमायां दप्ता देवता सान्निध्यं भवति प्राणप्रतिष्ठायां दप्ता प्राणानां प्रतिष्ठा भवति होमास्मिन्यां महादेवी सन्निधौ जप्ता महामृत्युं तरति सा महामृत्युं तरति या एवं वेद इत्युपनिषत्। ॐ ह्रीं हिरण्यवर्णां हरिणीं सुवर्णारजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो मावः तां मावः जातवेदो लक्ष्मीं मृगामिनीं यस्यां हिरण्यमिन्देयमगामस्वं पुरुषानहम् अश्वपूर्वामृतमध्यामस्तिनादप्रबोधिनीं श्रियं देवीमुपहवै श्रीर्मादेवी दुसरां तां शोचनामिन्नपाकाराम् आर्द्रां जलन्तीं तप्तां तर्पयन्तीं तन्मे सदां पद्मवर्णां तां विहोपहवै श्रियं चन्द्रां प्रभासां यस्या जलन्तीं श्रीं लोके देवजुष्टावतारां तां पद्मिनीं शरणमहं प्रपद्ये लक्ष्मीं विनश्यतां तां वृणे आदित्यवर्णे तपसोदयातो वृक्षतवल्लः तस्य फलानतपसानन्दन्तो मायान्तरायास्वाया लक्ष्मी उपैतमां देवसखा कीर्तिस्य मणिनासः प्रादुर्भूतो सराश्रेष्वन् कीर्तिमृद्धिं ददात्मि चित्तवासामलां ज्येष्ठां लक्ष्मीं नाशयाम्यहम् अभूतिं समृद्धिं च सर्वान्निर्णमे गृहात् गन्धर्वारां दुराधर्षां नित्यपुष्टाङ्करेषणे ईश्वरीं सर्वभूतानां मनसा कामनाकोटिं वाचा दत्यमसीमहे वसूनां रूपमन्यस्य मयि श्रेतामिषः कर्दमेन प्रजाभूता मयि सम्भव कर्दम श्रियं वासे मे कुले मातरं पद्मवालिनीम् आपात्रं सृष्टिग्रहाणि चिल्लीतस्मे गृहे निजदेवी मातरं श्रियं वासे मे कुले आर्द्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो मावः आर्द्रां व्याकरणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो मावः
ताम्मावाजातवेदो लक्ष्मीमनुकामिनीं यस्यामनिन्नं प्रभूतं गावो दास्यस्वन्विन्देयं पुरुषाणां याचते प्रेतो भूत्वा जह्यादाजमन्महं सूक्तं पञ्चदशर्चं च श्रीकामः सततं जपेत् श्रीकामः सततं जपेत् महालक्ष्म्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात्। हरिः ओम्। जयन्ती मंगला काली भद्रकाली कपालिनी दुर्गा क्षमा शिवा धात्री स्वाहा स्वधा नमोस्तुते। नमो देव्यै महादेव्यै शिवायै सततं नमः। नमः प्रकृते भद्रायै नियता प्रणता स्मताम् नियता प्रणता स्मताम्। ओम देवी प्रपन्नार्तिहरे प्रसीद प्रसीद मातर्जगतोऽखिलस्य प्रसीद विश्वेश्वरि पाहि विश्वं त्वमीश्वरी देवी चराचरस्य त्वमीश्वरी देवी चराचरस्य महाभिषेकं समर्पयामि। ओम ऐं ह्रीं श्रीं श्रीमात्रे नमः अर्चयामि। ओम ऐं ह्रीं श्रीं श्रीमहाराज्ञै नमः अर्चयामि। ओम ऐं ह्रीं श्रीं श्रीमत्सिंहासनेश्वर्यै नमः अर्चयामि। ओम ऐं ह्रीं श्रीं चिदग्निकुण्डसम्भूतायै नमः अर्चयामि। ओम ऐं ह्रीं श्रीं देवकार्यसमुद्यतायै नमः अर्चयामि। ओम ऐं ह्रीं श्रीं उद्यर्भानुसहस्राभायै नमः अर्चयामि। ओम ऐं ह्रीं श्रीं चतुर्बाहुसमन्वितायै नमः अर्चयामि। ओम ऐं ह्रीं श्रीं रागस्वरूपपासाढ्यायै नमः अर्चयामि। ओम ऐं ह्रीं श्रीं क्रोधाकाराङ्कुशोज्ज्वलायै नमः अर्चयामि। ओम ऐं ह्रीं श्रीं मनोरूपेक्षुकोदण्डायै नमः अर्चयामि। ओम ऐं ह्रीं श्रीं पञ्चतन्मात्रशायकायै नमः अर्चयामि। ओम ऐं ह्रीं श्रीं निजारुणप्रभापूरमज्जरब्रह्माण्डमण्डलायै नमः अर्चयामि। ओम ऐं ह्रीं श्रीं चम्पकाशोकपुन्नागसौगन्धे कलशत्वचायै नमः अर्चयामि। ओम ऐं ह्रीं श्रीं कुरुविन्द्रमणिश्रेणी कनत्कोटिर्मण्डितायै नमः अर्चयामि। ओम ऐं ह्रीं श्रीं अष्टमे चन्द्रविभ्राजादलिकस्थलशोभितायै नमः अर्चयामि। ओम ऐं ह्रीं श्रीं मुखचन्द्रकलङ्कावामृगनाभिविशेषिकायै नमः अर्चयामि। ओम ऐं ह्रीं श्रीं वदनस्मरमाङ्गल्यगृहतोरणचिल्लिकायै नमः अर्चयामि। ओम ऐं ह्रीं श्रीं भक्तलक्ष्मी परिवाहचलन्मीनाभलोचनायै नमः अर्चयामि। ओम ऐं ह्रीं श्रीं नवचम्पकपुष्पाभानासादण्डविराजितायै नमः अर्चयामि। ओम ऐं ह्रीं श्रीं ताराकान्तितिरस्कारी नासाभरणभासुरायै नमः अर्चयामि। ओम ऐं ह्रीं श्रीं कदम्बमञ्जलीक्लप्तकर्णपूरमनोहरायै नमः अर्चयामि। ओम ऐं ह्रीं श्रीं ताटङ्गयुगुलीभूतोत्प्लोटपमण्डलायै नमः अर्चयामि। ओम ऐं ह्रीं श्रीं पद्मरागशिलादर्शपरिभालकपोलभुवे नमः अर्चयामि। ओम ऐं ह्रीं श्रीं नवबिन्दुं बिम्बश्रीनकारिदशनक्षरायै नमः अर्चयामि। ओम ऐं ह्रीं श्रीं शुद्धविद्याङ्कुराकारद्विटङ्कृद्योर्जलायै नमः अर्चयामि। ओम ऐं ह्रीं श्रीं कर्पूरवीटिकामोदासनाकरसिरिगन्धरायै नमः अर्चयामि। ओम ऐं ह्रीं श्रीं निजसंलापमाधुर्यवनिर्भट्सत्कच्छप्त्यै नमः अर्चयामि। ओम ऐं ह्रीं श्रीं मन्दस्मृतिप्रभापूरामज्जत्कामे समानसायै नमः अर्चयामि। ओम ऐं ह्रीं श्रीं अनाकुलतसादृश्यचिबुकश्रीविराजितायै नमः अर्चयामि। ह्रीं श्रीं कामेशबद्धमाङ्गल्यसूत्रशोभितकन्धरायै नमः अर्चयामि। ओम ऐं ह्रीं श्रीं कनकाङ्गरकेयूरकमनीयभुजान्वितायै नमः अर्चयामि। ओम ऐं ह्रीं श्रीं रत्नग्रेवे चिन्ताकालोलमुक्ताफलान्वितायै नमः अर्चयामि। ओम ऐं ह्रीं श्रीं कामेश्वरप्रेमरत्नमणिपणुतप्रस्तन्यै नमः अर्चयामि। ओम ऐं ह्रीं श्रीं नाभ्यालबालरोमाललतापल्कचद्वये नमः अर्चयामि। ओम ऐं ह्रीं श्रीं लक्षलोमतालताधारतासमन्ये मध्यमायै नमः अर्चयामि। ओम ऐं ह्रीं श्रीं स्तनभारदलन्मध्यपट्टबन्धवलित्र्यायै नमः अर्चयामि। ओम ऐं ह्रीं श्रीं अरुणारुणकौसुम्भावस्त्रभासत्कटीतट्यै नमः अर्चयामि। ओम ऐं ह्रीं श्रीं रत्नकिङ्किणकारम्यरसनारामघोषितायै नमः ओम अर्चयामि। ऐं ह्रीं श्रीं कामेशज्ञातसौभाग्यमार्दरध्वान्वितायै नमः अर्चयामि। ओम ऐं ह्रीं श्रीं माणिक्यमुकुटाकाराजानुद्वयविराजितायै नमः अर्चयामि। ओम ऐं ह्रीं श्रीं इन्द्रगोपपरिक्षिप्ता स्मरणतूडाभजङ्गिकायै नमः अर्चयामि। ओम ऐं ह्रीं श्रीं गूढगुल्फायै नमः अर्चयामि। ओम ऐं ह्रीं श्रीं कूर्मपृष्ठज्येष्णुप्रबलान्वितायै नमः अर्चयामि। ओम ऐं ह्रीं श्रीं नखदीदितसज्जन्नमज्जिन्नतमोगुणायै नमः अर्चयामि। ओम ऐं ह्रीं श्रीं पदद्वयप्रभाजालाप्राकृतसरोरुहायै नमः अर्चयामि। ओम ऐं ह्रीं श्रीं सिञ्जानमणिमञ्जीरमण्डितश्रीपदाम्बुजायै नमः अर्चयामि। ओम ऐं ह्रीं श्रीं मरालीमन्दगमनायै नमः अर्चयामि। ओम ऐं ह्रीं श्रीं
महालावण्यसेवधाय नमः अर्चयामि ऐं ह्रीं श्रीं सर्वारुणायै नमः अर्चयामि ऐं ह्रीं श्रीं मनोवाद्याङ्ग्यै नमः अर्चयामि ऐं ह्रीं श्रीं सर्वाभरणभूषितायै नमः अर्चयामि ऐं ह्रीं श्रीं शिवकामेश्वराङ्कस्थायै नमः अर्चयामि ऐं ह्रीं श्रीं शिवायै नमः अर्चयामि ऐं ह्रीं श्रीं स्वाधीनवल्लभायै नमः अर्चयामि ऐं ह्रीं श्रीं सुमेरो मध्यशृङ्गस्थायै नमः अर्चयामि ऐं ह्रीं श्रीं श्रीमन्नगरनायिकायै नमः अर्चयामि ऐं ह्रीं श्रीं चिन्तामणिघान्तस्थायै नमः अर्चयामि ऐं ह्रीं श्रीं पञ्चब्रह्मासनस्थितायै नमः अर्चयामि ऐं ह्रीं श्रीं पद्माटवे संस्थायै नमः अर्चयामि ऐं ह्रीं श्रीं कदम्बवनवासिन्यै नमः अर्चयामि ऐं ह्रीं श्रीं सुरासागरमध्यस्थायै नमः अर्चयामि ऐं ह्रीं श्रीं कामाक्ष्यै नमः अर्चयामि ऐं ह्रीं श्रीं कामदायिन्यै नमः अर्चयामि ऐं ह्रीं श्रीं देवर्षिगणसङ्घातस्तूयमानात्मवैभवायै नमः अर्चयामि ऐं ह्रीं श्रीं भण्डासुरोदयुक्तशक्तिसेनासमन्वितायै नमः अर्चयामि ऐं ह्रीं श्रीं सम्पत्करीसमारूढ सिन्धुरवृतसेवितायै नमः अर्चयामि ऐं ह्रीं श्रीं स्वारूढाधिष्ठिरासो कोटिकोटिभ्रावृतायै नमः अर्चयामि ऐं ह्रीं श्रीं श्रीचक्रराजरथारूढ सर्वायुधपरिष्कृतायै नमः अर्चयामि चक्रधारूढ मन्त्रिणी परिसेवितायै नमः अर्चयामि ऐं ह्रीं श्रीं गिरिचक्रधारूढ धन्यनाथ पुरस्कृतायै नमः अर्चयामि ऐं ह्रीं श्रीं ज्वालामालिनकाक्षिप्तवाहिनी प्राकारमध्यगायै नमः अर्चयामि ऐं ह्रीं श्रीं मण्डसन्नवदोद्यक्तशक्तिविक्रमहर्षितायै नमः अर्चयामि ऐं ह्रीं श्रीं नित्यापराक्रमटोपनिरीक्षणसमुत्सुकायै नमः अर्चयामि ऐं ह्रीं श्रीं मण्डसर्वदोद्यक्तबालविक्रमनन्दितायै नमः अर्चयामि ऐं ह्रीं श्रीं मन्त्रण्यं व्यावृचिताविसङ्गततोषितायै नमः अर्चयामि ऐं ह्रीं श्रीं सुखपर्णहरणवाराही वीरनन्दितायै नमः अर्चयामि ऐं ह्रीं श्रीं कामेश्वरमुखालोककल्पितश्रीगणेश्वरायै नमः अर्चयामि ऐं ह्रीं श्रीं महागणेशनिर्विघ्नभगिनेन्द्रप्रार्थितायै नमः अर्चयामि ऐं ह्रीं श्रीं भण्डासुरनिर्मुक्तशस्त्रप्रत्यर्षमर्शन्यै नमः अर्चयामि ऐं ह्रीं श्रीं कराङ्गुलिनखत्पन्ननारायणदशाकृत्यै नमः अर्चयामि ऐं ह्रीं श्रीं महापाशुपतास्तग्निर्दग्धासुरसैनिकायै नमः अर्चयामि ऐं ह्रीं श्रीं कामेश्वराकृष्णनिर्दग्धासुमण्डासुरशून्निकायै नमः अर्चयामि ऐं ह्रीं श्रीं ब्रह्मोपेन्द्रमहेन्द्रादि देवसंसर्वैभवायै नमः अर्चयामि ऐं ह्रीं श्रीं हरणेत्राग्निसन्दग्धः कामसञ्जीवनौषध्यै नमः अर्चयामि ऐं ह्रीं श्रीं श्रीमद्वाग्भोकूटैकस्वरूपमौपङ्कजायै नमः अर्चयामि ऐं ह्रीं श्रीं कण्ठाधाकरिपर्यन्तमध्यकूटस्वरूपिण्यै नमः अर्चयामि ऐं ह्रीं श्रीं शक्तिकूटैकतापन्नकट्टिरभागधारिण्यै नमः अर्चयामि ऐं ह्रीं श्रीं मूलमन्त्रात्मिकायै नमः अर्चयामि ऐं ह्रीं श्रीं मूलकूटत्रयकलेवरायै नमः अर्चयामि ऐं ह्रीं श्रीं कुलामृतैकरसिकायै नमः अर्चयामि ऐं ह्रीं श्रीं कुलसङ्केतपालिन्यै नमः अर्चयामि ऐं ह्रीं श्रीं कुलाङ्गनायै नमः अर्चयामि ऐं ह्रीं श्रीं कुलान्तस्थायै नमः अर्चयामि ऐं ह्रीं श्रीं कौलिन्यै नमः अर्चयामि ऐं ह्रीं श्रीं कुलयोगिन्यै नमः अर्चयामि ऐं ह्रीं श्रीं कुलायै नमः ऐं अर्चयामि ह्रीं श्रीं समयान्तस्थायै नमः अर्चयामि ऐं ह्रीं श्रीं समयाचारतत्परायै नमः अर्चयामि ऐं ह्रीं श्रीं मूलाधारैकनिलयायै नमः अर्चयामि ऐं ह्रीं श्रीं ब्रह्मग्रन्थविभेदिन्यै नमः अर्चयामि ऐं ह्रीं श्रीं मणिपुरान्तरुदितायै नमः अर्चयामि ऐं ह्रीं श्रीं विष्णुग्रन्थिविभेदिन्यै नमः ऐं अर्चयामि ह्रीं श्रीं आज्ञाचक्रान्तरालस्थायै नमः अर्चयामि ऐं ह्रीं श्रीं रुद्रग्रन्थिविभेदिन्यै नमः अर्चयामि ऐं ह्रीं श्रीं सहस्राराम्बुजारूढायै नमः अर्चयामि ऐं ह्रीं श्रीं सुरासाराभिवर्धिन्यै नमः अर्चयामि ऐं ह्रीं श्रीं तड्डिलतासमर्च्यै नमः ऐं अर्चयामि ह्रीं श्रीं षट्चक्रोकरसंसिरायै नमः अर्चयामि ऐं ह्रीं श्रीं महाशक्त्यै नमः अर्चयामि ऐं ह्रीं श्रीं कुण्डलिन्यै नमः अर्चयामि ऐं ह्रीं श्रीं विशुतन्तुतनीयस्यै नमः अर्चयामि ऐं ह्रीं श्रीं भवान्यै नमः अर्चयामि ऐं ह्रीं श्रीं भावनागम्यायै नमः अर्चयामि ऐं ह्रीं श्रीं भवारण्यकुठारिकायै नमः अर्चयामि ऐं ह्रीं श्रीं भद्रप्रियायै नमः अर्चयामि ऐं ह्रीं श्रीं भद्रमूर्तये नमः अर्चयामि ऐं ह्रीं श्रीं भक्तसौभाग्यदायिन्यै नमः ऐं अर्चयामि ह्रीं श्रीं भक्तिप्रियायै नमः अर्चयामि ऐं ह्रीं श्रीं भक्तिगम्यायै नमः अर्चयामि ऐं ह्रीं श्रीं भक्तिवस्यायै नमः अर्चयामि ऐं ह्रीं श्रीं भयापहायै नमः ऐं अर्चयामि ह्रीं श्रीं सम्भव्यै नमः अर्चयामि ऐं ह्रीं श्रीं शारदाराध्यायै नमः ऐं अर्चयामि ह्रीं श्रीं सर्वाण्यै नमः ऐं अर्चयामि ह्रीं श्रीं सर्वदायिन्यै नमः अर्चयामि
अर्चयामि ऐं ह्रीं श्रीं शङ्कर्यै नमः अर्चयामि ऐं ह्रीं श्रीं श्रीकर्यै नमः अर्चयामि ऐं ह्रीं श्रीं साध्व्यै नमः अर्चयामि ऐं ह्रीं श्रीं शरच्चन्द्रनिवारणाय नमः अर्चयामि ऐं ह्रीं श्रीं सातोदर्यै नमः अर्चयामि ऐं ह्रीं श्रीं शान्तिमत्यै नमः अर्चयामि ऐं ह्रीं श्रीं निराधारायै नमः अर्चयामि ऐं ह्रीं श्रीं निरञ्जनायै नमः अर्चयामि ऐं ह्रीं श्रीं निर्लेपायै नमः अर्चयामि ऐं ह्रीं श्रीं निर्मलायै नमः अर्चयामि ऐं ह्रीं श्रीं निरत्ययायै नमः अर्चयामि ऐं ह्रीं श्रीं निराकारायै नमः अर्चयामि ऐं ह्रीं श्रीं निराकुलायै नमः अर्चयामि ऐं ह्रीं श्रीं निर्गुणायै नमः अर्चयामि ऐं ह्रीं श्रीं निष्कलायै नमः ऐं अर्चयामि ह्रीं श्रीं शान्तायै नमः ऐं अर्चयामि ह्रीं श्रीं निष्कामायै नमः ऐं अर्चयामि ह्रीं श्रीं निरुपप्लवायै नमः ऐं अर्चयामि ह्रीं श्रीं नित्यमुक्तायै नमः अर्चयामि ऐं ह्रीं श्रीं निर्विकारायै नमः अर्चयामि ऐं ह्रीं श्रीं निष्प्रपञ्चायै नमः अर्चयामि ऐं ह्रीं श्रीं निराश्रयायै नमः अर्चयामि ऐं ह्रीं श्रीं नित्यशुद्धायै नमः अर्चयामि ऐं ह्रीं श्रीं नित्यबुद्धायै नमः ऐं अर्चयामि ह्रीं श्रीं निरवध्यायै नमः ऐं अर्चयामि ह्रीं श्रीं निरन्तरायै नमः ऐं अर्चयामि ह्रीं श्रीं निष्कारणायै नमः अर्चयामि ॐ ऐं ह्रीं श्रीं निष्कलङ्कायै नमः अर्चयामि ॐ ऐं ह्रीं श्रीं निरुपाधये नमः अर्चयामि ऐं ह्रीं श्रीं निरीश्वरायै नमः अर्चयामि ऐं ह्रीं श्रीं निरागायै नमः ऐं अर्चयामि ह्रीं श्रीं रागमथन्ये नमः अर्चयामि ऐं ह्रीं श्रीं नर्मदायै नमः ऐं अर्चयामि ह्रीं श्रीं मदनासिन्ये नमः अर्चयामि ऐं ह्रीं श्रीं निश्चिन्तायै नमः अर्चयामि ऐं ह्रीं श्रीं निरहङ्कारायै नमः अर्चयामि ऐं ह्रीं श्रीं निर्मोहायै नमः अर्चयामि ऐं ह्रीं श्रीं मोहनासिन्ये नमः अर्चयामि ऐं ह्रीं श्रीं निर्ममायै नमः अर्चयामि ऐं ह्रीं श्रीं ममताहन्त्रे नमः अर्चयामि ऐं ह्रीं श्रीं निष्पापायै नमः अर्चयामि ऐं ह्रीं श्रीं पापनासिन्ये नमः अर्चयामि ऐं ह्रीं श्रीं निष्क्रोधायै नमः अर्चयामि ऐं ह्रीं श्रीं क्रोधसमन्ये नमः ऐं अर्चयामि ह्रीं श्रीं निर्लोभायै नमः अर्चयामि ऐं ह्रीं श्रीं लोभनासिन्ये नमः अर्चयामि ऐं ह्रीं श्रीं निसंशयायै नमः अर्चयामि ऐं ह्रीं श्रीं संशयघ्ने नमः ऐं अर्चयामि ह्रीं श्रीं निर्भवायै नमः ऐं अर्चयामि ह्रीं श्रीं भवनासिन्ये नमः ऐं अर्चयामि ह्रीं श्रीं निर्विकल्पायै नमः अर्चयामि ऐं ह्रीं श्रीं निराबाधायै नमः अर्चयामि ऐं ह्रीं श्रीं निर्भेदायै नमः अर्चयामि ऐं ह्रीं श्रीं भेदनासिन्ये नमः अर्चयामि ऐं ह्रीं श्रीं निर्नाशायै नमः अर्चयामि ऐं ह्रीं श्रीं मृत्युमथन्ये नमः अर्चयामि ऐं ह्रीं श्रीं निष्क्रियायै नमः अर्चयामि ऐं ह्रीं श्रीं निष्परिग्रहायै नमः अर्चयामि ऐं ह्रीं श्रीं निस्तुलायै नमः अर्चयामि ऐं ह्रीं श्रीं नीलचक्रायै नमः अर्चयामि ऐं ह्रीं श्रीं निर्पायायै नमः अर्चयामि ऐं ह्रीं श्रीं निरत्ययायै नमः ऐं अर्चयामि ह्रीं श्रीं दुर्लभायै नमः ऐं अर्चयामि ह्रीं श्रीं दुर्गमायै नमः अर्चयामि ऐं ह्रीं श्रीं दुर्गायै नमः अर्चयामि ऐं ह्रीं श्रीं दुःखहन्त्रे नमः अर्चयामि ऐं ह्रीं श्रीं सुखप्रदायै नमः अर्चयामि ऐं ह्रीं श्रीं दुष्टदूरायै नमः अर्चयामि ऐं ह्रीं श्रीं दुराचारसमन्ये नमः ऐं अर्चयामि ह्रीं श्रीं दोषवर्जितायै नमः अर्चयामि ऐं ह्रीं श्रीं सर्वज्ञायै नमः अर्चयामि ऐं ह्रीं श्रीं शारदकरुणायै नमः अर्चयामि ऐं ह्रीं श्रीं समानाधिकवर्जितायै नमः अर्चयामि ऐं ह्रीं श्रीं सर्वशक्तिमय्यै नमः अर्चयामि ऐं ह्रीं श्रीं सर्वमङ्गलायै नमः अर्चयामि अर्चयामि ॐ ऐं ह्रीं श्रीं सद्गतिप्रदायै नमः अर्चयामि ॐ ऐं ह्रीं श्रीं सर्वेश्वर्यै नमः अर्चयामि ॐ ऐं ह्रीं श्रीं सर्वमय्यै नमः अर्चयामि ॐ ऐं ह्रीं श्रीं सर्वमन्त्रस्वरूपिण्यै नमः अर्चयामि ॐ ऐं ह्रीं श्रीं सर्वयन्त्रात्मिकायै नमः अर्चयामि ॐ ऐं ह्रीं श्रीं सर्वतन्त्ररूपायै नमः अर्चयामि ॐ ऐं ह्रीं श्रीं मनोन्मन्ये नमः अर्चयामि ॐ ऐं ह्रीं श्रीं माहेश्वर्यै नमः अर्चयामि ॐ ऐं ह्रीं श्रीं महादेव्यै नमः अर्चयामि ॐ ऐं ह्रीं श्रीं महालक्ष्मी नमः अर्चयामि ॐ ह्रीं श्रीं मृडप्रियायै नमः अर्चयामि ॐ ह्रीं श्रीं महारूपायै नमः अर्चयामि ॐ ऐं ह्रीं श्रीं महापूज्यायै नमः अर्चयामि ॐ ह्रीं श्रीं महापातकनाशिन्यै नमः अर्चयामि ॐ ह्रीं श्रीं महामायायै नमः अर्चयामि ॐ ह्रीं श्रीं महासत्यायै नमः अर्चयामि ॐ ह्रीं श्रीं महाशक्त्यै नमः अर्चयामि ॐ ह्रीं श्रीं महारत्यै नमः अर्चयामि ॐ ह्रीं श्रीं महाभोगायै नमः अर्चयामि ॐ ह्रीं श्रीं महेश्वर्यायै नमः अर्चयामि ॐ ह्रीं श्रीं महावीर्यायै नमः अर्चयामि ॐ ह्रीं श्रीं महाबलायै नमः अर्चयामि ॐ ह्रीं श्रीं महासद्यै नमः अर्चयामि ॐ
श्रीं महायोगेश्वरेश्वर्यै नमः अर्चयामि ऐं ह्रीं श्रीं महातन्त्रायै नमः अर्चयामि ऐं ह्रीं श्रीं महामन्त्रायै नमः अर्चयामि ऐं ह्रीं श्रीं महायन्त्रायै नमः अर्चयामि ऐं ह्रीं श्रीं महासनायै नमः अर्चयामि ऐं ह्रीं श्रीं महायाग्रमाराध्यायै नमः अर्चयामि ऐं ह्रीं श्रीं महाभैरवपूजितायै नमः अर्चयामि ऐं ह्रीं श्रीं महेश्वर महाकल्पन महाताण्डवसाक्षिण्ये नमः अर्चयामि ऐं ह्रीं श्रीं महाकामेशमहेश्यै नमः अर्चयामि ऐं ह्रीं श्रीं महात्रिपुरसुन्दर्यै नमः अर्चयामि ऐं ह्रीं श्रीं चतुष्षष्टिविचाराढ्यायै नमः अर्चयामि ऐं ह्रीं चतुष्षष्टिकलामय्यै नमः अर्चयामि ऐं ह्रीं श्रीं महाचतुष्षष्टिकोटियोगिनीगणसेवितायै नमः अर्चयामि ऐं श्रीं मनुविद्यायै नमः अर्चयामि चन्द्रविद्यायै नमः अर्चयामि चन्द्रमण्डलमध्यगायै नमः अर्चयामि श्रीं चारुरूपायै नमः अर्चयामि श्रीं चारुहासायै नमः अर्चयामि श्रीं चारुचन्द्रकलाधरायै नमः अर्चयामि श्रीं चराचरजगन्नाथायै नमः अर्चयामि श्रीं चक्रराजनिकेतनायै नमः अर्चयामि श्रीं पार्वत्यै नमः अर्चयामि श्रीं पद्मनयनायै नमः अर्चयामि श्रीं पद्मरागसमप्रभायै नमः अर्चयामि श्रीं पञ्चप्रेतसनासीनायै नमः अर्चयामि श्रीं पञ्चब्रह्मस्वरूपिण्ये नमः अर्चयामि श्रीं चिन्मय्ये नमः अर्चयामि श्रीं परमानन्दायै नमः अर्चयामि विज्ञानघनरूपिण्ये नमः अर्चयामि श्रीं ध्यानध्यात्रेधेयरूपायै नमः अर्चयामि श्रीं धर्माधर्मविवर्जितायै नमः अर्चयामि श्रीं विश्वरूपायै नमः अर्चयामि श्रीं जागरण्ये नमः अर्चयामि श्रीं स्वापन्त्यै नमः अर्चयामि श्रीं तेजसात्मिकायै नमः अर्चयामि श्रीं सुप्तायै नमः अर्चयामि ॐ ऐं ह्रीं श्रीं प्रज्ञात्मिकायै नमः अर्चयामि ऐं ह्रीं श्रीं तुर्यायै नमः अर्चयामि ऐं ह्रीं श्रीं सर्वावस्थाविवर्जितायै नमः अर्चयामि ऐं ह्रीं श्रीं सृष्टिकर्त्रे नमः अर्चयामि ऐं ह्रीं श्रीं ब्रह्मरूपायै नमः अर्चयामि ऐं ह्रीं श्रीं गोप्त्रे नमः अर्चयामि ऐं ह्रीं श्रीं गोविन्दरूपिण्ये नमः अर्चयामि ऐं ह्रीं श्रीं संहारिण्ये नमः अर्चयामि ऐं ह्रीं श्रीं रुद्ररूपायै नमः ऐं अर्चयामि ह्रीं श्रीं तिरोधानकर्यै नमः ऐं अर्चयामि ह्रीं श्रीं ईश्वर्यै नमः ऐं अर्चयामि ह्रीं श्रीं सदाशिवायै नमः अर्चयामि ऐं ह्रीं श्रीं अनुग्रहदायै नमः अर्चयामि ऐं ह्रीं श्रीं पञ्चकृत्यपरायणायै नमः अर्चयामि ऐं ह्रीं श्रीं भानुमण्डलमध्यस्थायै नमः अर्चयामि ऐं ह्रीं श्रीं भैरव्यै नमः अर्चयामि ऐं ह्रीं श्रीं भगमालिन्यै नमः ऐं अर्चयामि ह्रीं श्रीं पद्मासनायै नमः अर्चयामि ऐं ह्रीं श्रीं भगवत्यै नमः अर्चयामि ऐं ह्रीं श्रीं पद्मनाभसहोदर्यै नमः अर्चयामि ऐं ह्रीं श्रीं उन्मेषनिमिषोत्पन्नविपन्नभुवनावल्यै नमः अर्चयामि ऐं ह्रीं श्रीं सहस्रशीर्षवदनायै नमः अर्चयामि ऐं ह्रीं श्रीं सहस्राक्ष्यै नमः अर्चयामि ऐं ह्रीं श्रीं सहस्रपदे नमः अर्चयामि ऐं ह्रीं श्रीं महाब्रह्मकीर्तजनन्यै नमः अर्चयामि ऐं ह्रीं श्रीं वर्णाश्रमविधायिन्यै नमः अर्चयामि ऐं ह्रीं श्रीं निजज्ञारूपनिगमायै नमः अर्चयामि ऐं ह्रीं श्रीं पुण्यफलप्रदायै नमः अर्चयामि ऐं ह्रीं श्रीं श्रुतसीमन्तसिन्दूरीकृतपादाब्जधूलिकायै नमः अर्चयामि ऐं ह्रीं श्रीं सकलागमसन्दोह शक्तिसम्पुटिमौक्तिकायै नमः अर्चयामि ऐं ह्रीं श्रीं पुरुषार्थप्रदायै नमः अर्चयामि ऐं ह्रीं श्रीं पूर्णायै नमः ऐं अर्चयामि ह्रीं श्रीं भोगिन्यै नमः ऐं अर्चयामि ह्रीं श्रीं भुवनेश्वर्यै नमः ऐं अर्चयामि ह्रीं श्रीं अम्बिकायै नमः ऐं अर्चयामि ह्रीं श्रीं अनादिनिधनायै नमः ऐं अर्चयामि ह्रीं श्रीं हरब्रह्मेन्द्रसेवितायै नमः अर्चयामि ऐं ह्रीं श्रीं नारायण्यै नमः ऐं अर्चयामि ह्रीं श्रीं नाथरूपायै नमः ऐं अर्चयामि ह्रीं श्रीं नामरूपविवर्जितायै नमः ऐं अर्चयामि ह्रीं श्रीं ह्रीङ्कार्यै नमः ऐं अर्चयामि ह्रीं श्रीं ह्रीमत्यै नमः ऐं अर्चयामि ह्रीं श्रीं हृदयायै नमः ऐं अर्चयामि ह्रीं श्रीं हेयोपार्यवर्जितायै नमः ऐं अर्चयामि ह्रीं श्रीं राजराजार्चितायै नमः ऐं अर्चयामि ह्रीं श्रीं राज्ञै नमः ऐं अर्चयामि ह्रीं श्रीं रम्यायै नमः अर्चयामि ह्रीं श्रीं राजीवलोचनायै नमः अर्चयामि ह्रीं श्रीं रञ्जन्यै नमः अर्चयामि ह्रीं श्रीं रमण्यै नमः अर्चयामि ह्रीं रस्यायै नमः अर्चयामि ह्रीं ऋणकिङ्किणमेखलायै नमः अर्चयामि ह्रीं रमायै नमः अर्चयामि ह्रीं राकेन्दुवदनायै नमः अर्चयामि ह्रीं रतरूपायै नमः अर्चयामि श्रीं रतिप्रियायै नमः अर्चयामि श्रीं रक्षाकर्यै नमः अर्चयामि श्रीं राक्षसग्ने नमः अर्चयामि ह्रीं श्रीं रामायै नमः अर्चयामि ह्रीं श्रीं रमणलम्पटायै नमः अर्चयामि श्रीं काम्यायै नमः अर्चयामि ह्रीं श्रीं कामकलारूपायै नमः अर्चयामि ह्रीं श्रीं करमुकुसुमप्रियायै नमः अर्चयामि ह्रीं श्रीं कल्याण्यै नमः अर्चयामि ह्रीं श्रीं जगदीकन्दायै नमः अर्चयामि ह्रीं श्रीं करुणारसरागरायै नमः अर्चयामि ह्रीं श्रीं कलावत्यै नमः अर्चयामि ह्रीं श्रीं कलालापायै नमः अर्चयामि ह्रीं श्रीं
कांतायै नमः अर्चयामि ह्रीं श्रीं कादम्बरी प्रियायै नमः अर्चयामि ह्रीं श्रीं वरदायै नमः अर्चयामि ह्रीं श्रीं वामनयनाय नमः अर्चयामि ह्रीं श्रीं वारुणीमरभिबलाय नमः अर्चयामि ह्रीं श्रीं विश्वाधिकाय नमः अर्चयामि ह्रीं श्रीं वेदवेद्याय नमः अर्चयामि ह्रीं श्रीं विन्ध्याचलनिवासिन्ये नमः अर्चयामि ह्रीं श्रीं विधात्रे नमः अर्चयामि ह्रीं श्रीं वेदजनन्ये नमः अर्चयामि ह्रीं श्रीं विष्णुमायायै नमः अर्चयामि ह्रीं श्रीं विलासिन्ये नमः अर्चयामि ह्रीं श्रीं क्षेत्रस्वरूपाय नमः अर्चयामि ह्रीं श्रीं क्षेत्रेश्ये नमः अर्चयामि ह्रीं श्रीं क्षेत्रक्षेत्रकपालिन्ये नमः अर्चयामि ह्रीं श्रीं क्षेत्रवृद्धिविनिर्मुक्ताय नमः अर्चयामि ह्रीं श्रीं क्षेत्रपालसमर्चिताय नमः अर्चयामि ह्रीं श्रीं विजयाय नमः अर्चयामि ह्रीं श्रीं विमलाय नमः अर्चयामि ह्रीं श्रीं वन्द्याय नमः अर्चयामि ह्रीं श्रीं वन्दारुण्यवत्सलाय नमः अर्चयामि ह्रीं श्रीं वाग्वादिन्ये नमः अर्चयामि ह्रीं श्रीं वामकेश्ये नमः अर्चयामि ह्रीं श्रीं महन्मण्डलवासिन्ये नमः अर्चयामि ह्रीं श्रीं भक्तिमत्कल्पलतिकाय नमः अर्चयामि ह्रीं श्रीं पशुपाशविमोचिन्ये नमः अर्चयामि ह्रीं श्रीं संहिताशेषपाषाण्डाय नमः अर्चयामि ह्रीं श्रीं सदाचारप्रवर्तिकाय नमः अर्चयामि ह्रीं श्रीं तापत्रेऽग्निसन्तप्तसमालादनचन्द्रिकाय नमः अर्चयामि ह्रीं श्रीं तरुण्ये नमः अर्चयामि ह्रीं श्रीं तापसाराध्याय नमः अर्चयामि ह्रीं श्रीं तनुमध्याय नमः अर्चयामि ह्रीं श्रीं तमोपहाय नमः अर्चयामि ह्रीं श्रीं चित्ते नमः अर्चयामि ह्रीं श्रीं तत्पदलक्ष्यार्थाय नमः अर्चयामि ह्रीं श्रीं चिदेकरस्वरूपिण्ये नमः अर्चयामि ह्रीं श्रीं स्वात्मानन्दलभीभूत ब्रह्माद्यानन्दसन्तप्ते नमः अर्चयामि ह्रीं श्रीं पराय नमः अर्चयामि ह्रीं श्रीं प्रत्यक्षितिरूपाय नमः अर्चयामि ह्रीं श्रीं ॐ ह्रीं श्रीं पत्न्यै नमः अर्चयामि ॐ ह्रीं श्रीं पश्यन्त्यै नमः अर्चयामि ॐ ह्रीं श्रीं परदेवतायै नमः अर्चयामि ॐ ह्रीं श्रीं मध्यमायै नमः अर्चयामि ॐ ह्रीं श्रीं वैखरीरूपायै नमः अर्चयामि ॐ ह्रीं श्रीं भक्तमानसन्तिकायै नमः अर्चयामि ॐ ह्रीं श्रीं कामेश्वरप्राणनाट्यै नमः अर्चयामि ॐ ह्रीं श्रीं कृताज्ञै नमः अर्चयामि ॐ ह्रीं श्रीं कामपूजितायै नमः अर्चयामि ॐ ह्रीं श्रीं शृङ्गारसम्पूर्णायै नमः अर्चयामि ॐ ह्रीं श्रीं जयायै नमः अर्चयामि ॐ ह्रीं श्रीं जालन्धरस्थितायै नमः अर्चयामि ॐ ह्रीं श्रीं ओढ्याणपीठनिलयायै नमः अर्चयामि ॐ ह्रीं श्रीं मिन्नमण्डलवासिन्ये नमः अर्चयामि ॐ ह्रीं श्रीं रोह्याक्रमाराध्यायै नमः अर्चयामि ॐ ह्रीं श्रीं रहस्रपणतर्पितायै नमः ॐ अर्चयामि ह्रीं श्रीं प्रसादिन्ये नमः अर्चयामि ॐ ह्रीं श्रीं विश्वसाक्षिण्ये नमः ॐ अर्चयामि ह्रीं श्रीं साक्षिवर्जितायै नमः ॐ अर्चयामि ह्रीं श्रीं षडङ्गदेवतायुक्तायै नमः अर्चयामि ॐ ह्रीं श्रीं षड्गुण्यपरिपूरितायै नमः अर्चयामि ॐ ह्रीं श्रीं नित्यक्लिन्नायै नमः अर्चयामि ॐ ह्रीं श्रीं निरुपमायै नमः अर्चयामि ॐ ह्रीं श्रीं निर्वाणसुखदायिन्ये नमः अर्चयामि ॐ ह्रीं श्रीं नित्यार्थषोडशिकारूपायै नमः अर्चयामि ॐ ह्रीं श्रीं श्रीकण्ठार्थशरीरिण्ये नमः अर्चयामि ॐ ह्रीं श्रीं प्रभावत्यै नमः अर्चयामि ॐ ह्रीं श्रीं प्रभारूपायै नमः अर्चयामि ॐ ह्रीं श्रीं प्रसिद्धायै नमः अर्चयामि ॐ ह्रीं श्रीं परमेश्वर्यै नमः अर्चयामि ॐ ह्रीं श्रीं मूलप्रकृत्यै नमः अर्चयामि ॐ ह्रीं श्रीं अव्यक्तायै नमः अर्चयामि ॐ ह्रीं श्रीं व्यक्त्याव्यक्तस्वरूपिण्ये नमः अर्चयामि ॐ ह्रीं श्रीं व्यापिन्यै नमः अर्चयामि अर्चयामि ॐ ऐं ह्रीं श्रीं विविधाकारायै नमः अर्चयामि ॐ ऐं ह्रीं श्रीं विद्यास्वरूपिण्ये नमः अर्चयामि ॐ ह्रीं श्रीं महाकामेशनयन कुमुदाल्यादकौमुद्यै नमः अर्चयामि ॐ ह्रीं श्रीं भक्तार्थतमो वेदभानुमद्भानुसंसुतायै नमः ॐ अर्चयामि ह्रीं श्रीं शिवदूत्यै नमः ॐ अर्चयामि ह्रीं श्रीं शिवाराध्यायै नमः ॐ अर्चयामि ह्रीं शिवमूर्त्यै नमः अर्चयामि ॐ ह्रीं शिवङ्कर्यै नमः अर्चयामि ॐ ह्रीं शिवप्रियायै नमः अर्चयामि ॐ ह्रीं शिवपरायै नमः अर्चयामि ॐ ह्रीं श्रीं श्रेष्ठायै नमः अर्चयामि ॐ ह्रीं श्रीं शिष्टपूजितायै नमः ॐ अर्चयामि ह्रीं श्रीं अप्रमेयायै नमः ॐ अर्चयामि ह्रीं श्रीं स्वप्रकाशाय नमः ॐ अर्चयामि ह्रीं श्रीं मनोवाचां गोचराय नमः अर्चयामि ॐ ह्रीं श्रीं चित्शक्त्यै नमः अर्चयामि ॐ ह्रीं श्रीं चेतनारूपायै नमः अर्चयामि ॐ ह्रीं श्रीं जडशक्त्यै नमः ॐ अर्चयामि ह्रीं श्रीं जडात्मिकायै नमः अर्चयामि ॐ ह्रीं श्रीं गायत्र्यै नमः ॐ अर्चयामि ह्रीं श्रीं व्याहृत्यै नमः अर्चयामि ॐ ह्रीं श्रीं संस्थायै नमः ॐ अर्चयामि ह्रीं श्रीं द्विजपत्नीसेवितायै नमः अर्चयामि ॐ ह्रीं
श्रीं तत्त्वासनायै नमः अर्चयामि ह्रीं श्रीं तस्मै नमः अर्चयामि ह्रीं श्रीं तुभ्यं नमः अर्चयामि ह्रीं श्रीं अय्यै नमः अर्चयामि ह्रीं श्रीं पञ्चकोशान्तरस्थितायै नमः अर्चयामि ह्रीं श्रीं निसिंहमहिम्ने नमः अर्चयामि ह्रीं श्रीं नित्ययौवनायै नमः अर्चयामि ह्रीं श्रीं मदशालिन्यै नमः अर्चयामि श्रीं मदघोरतरक्ताक्षे नमः अर्चयामि मदपाटलगण्डभुवे नमः अर्चयामि श्रीं चन्दनद्रविदिग्धाङ्गे नमः अर्चयामि श्रीं चाम्पेकुसुमप्रियायै नमः अर्चयामि ह्रीं श्रीं कुशलायै नमः अर्चयामि ह्रीं श्रीं कोमलाकारायै नमः अर्चयामि ह्रीं श्रीं कुरुकुल्लायै नमः अर्चयामि ह्रीं श्रीं कुलेश्वर्यै नमः अर्चयामि ह्रीं श्रीं कुरुकुण्डालज्जायै नमः अर्चयामि ह्रीं श्रीं कोलमार्गतत्परसेवितायै नमः अर्चयामि ह्रीं श्रीं कुमारगणनाथाम्बायै नमः अर्चयामि ह्रीं श्रीं तुष्टै नमः अर्चयामि ह्रीं श्रीं पुष्ट्यै नमः अर्चयामि ह्रीं श्रीं मत्यै नमः अर्चयामि ह्रीं श्रीं धृत्यै नमः अर्चयामि ह्रीं श्रीं शान्त्यै नमः अर्चयामि ह्रीं श्रीं स्वस्तिमत्यै नमः अर्चयामि ह्रीं श्रीं कान्त्यै नमः अर्चयामि ह्रीं श्रीं नन्दिन्यै नमः अर्चयामि ह्रीं श्रीं विघ्ननाशिन्यै नमः अर्चयामि तेजोवत्यै नमः अर्चयामि ह्रीं श्रीं त्रिनयनायै नमः अर्चयामि ह्रीं श्रीं लोलाक्षी कामरूपिण्यै नमः अर्चयामि ह्रीं श्रीं मालिन्यै नमः अर्चयामि ह्रीं श्रीं हंसिन्यै नमः अर्चयामि ह्रीं श्रीं मात्रे नमः अर्चयामि ह्रीं श्रीं मलयाचलवासिन्यै नमः अर्चयामि ह्रीं श्रीं सुमुख्यै नमः अर्चयामि ह्रीं श्रीं नलिन्यै नमः अर्चयामि ह्रीं श्रीं शुभ्रुवे नमः अर्चयामि ह्रीं श्रीं शोभनायै नमः अर्चयामि ह्रीं श्रीं सुरनायिकायै नमः अर्चयामि कालकण्ठे नमः अर्चयामि ह्रीं श्रीं कान्तिमत्यै नमः अर्चयामि ह्रीं श्रीं शोभिन्यै नमः अर्चयामि ह्रीं श्रीं सूक्ष्मरूपिण्यै नमः अर्चयामि ह्रीं श्रीं मधुरेश्वर्यै नमः अर्चयामि ह्रीं श्रीं वामदेव्यै नमः अर्चयामि ह्रीं श्रीं वयोवस्साविवर्धितायै नमः अर्चयामि ह्रीं श्रीं सिद्धेश्वर्यै नमः अर्चयामि ह्रीं श्रीं सिद्धिविद्यायै नमः अर्चयामि ह्रीं श्रीं सिद्धिमात्रे नमः अर्चयामि ह्रीं श्रीं यशस्विन्यै नमः अर्चयामि ह्रीं श्रीं विशुद्धिचक्रनिलयायै नमः अर्चयामि ह्रीं श्रीं आरक्तवर्णायै नमः अर्चयामि ह्रीं श्रीं त्रिलोचनायै नमः अर्चयामि ह्रीं श्रीं कट्वाङ्गादिप्रहरणायै नमः अर्चयामि ह्रीं श्रीं वर्णैकसमन्वितायै नमः अर्चयामि ह्रीं श्रीं पायसान्नप्रियायै नमः अर्चयामि ह्रीं श्रीं तुक्स्थायै नमः अर्चयामि ह्रीं श्रीं पशुलोकभयङ्कर्यै नमः अर्चयामि ह्रीं श्रीं अमृतादिमहाशक्तिसमृतायै नमः अर्चयामि ह्रीं श्रीं डाकिनेश्वर्यै नमः अर्चयामि ह्रीं श्रीं अनाहताब्धिनिलयायै नमः अर्चयामि ह्रीं श्रीं श्यामाभायै नमः अर्चयामि ह्रीं श्रीं वदनद्वयायै नमः अर्चयामि ह्रीं श्रीं दृष्टोज्ज्वलायै नमः अर्चयामि ॐ ह्रीं श्रीं अक्षमालाधिधरायै नमः अर्चयामि ॐ ह्रीं श्रीं रुद्रसंस्थितायै नमः अर्चयामि ॐ ह्रीं श्रीं कालात्तरशक्तिभवृतायै नमः ॐ अर्चयामि ह्रीं श्रीं स्नुग्धोदनप्रियायै नमः ॐ अर्चयामि ह्रीं श्रीं महावीरेन्द्रवरदायै नमः ॐ अर्चयामि ह्रीं श्रीं राकिन्यम्बास्वरूपिण्यै नमः ॐ अर्चयामि ह्रीं श्रीं मणिपूराब्धिनिलयायै नमः ॐ अर्चयामि ह्रीं श्रीं वदनत्रयसंयुतायै नमः ॐ अर्चयामि ह्रीं श्रीं वज्राजकायुधोपेतायै नमः ॐ अर्चयामि ह्रीं श्रीं धामर्यादिभिरावृतायै नमः ॐ अर्चयामि ह्रीं श्रीं रक्तवर्णायै नमः ॐ अर्चयामि ह्रीं श्रीं मांसनिष्ठायै नमः ॐ अर्चयामि ह्रीं श्रीं गुणान्नाप्रीतमानसायै नमः ॐ अर्चयामि ह्रीं श्रीं समस्तभक्तसुखदायै नमः ॐ अर्चयामि ह्रीं लाकिन्यम्बास्वरूपिण्यै नमः ॐ अर्चयामि ह्रीं श्रीं स्वादिष्ठानां जगतायै नमः ॐ अर्चयामि ह्रीं श्रीं चतुर्वक्त्रमनोहरायै नमः ॐ अर्चयामि ह्रीं श्रीं शूलाद्यायुधसम्पन्नायै नमः ॐ अर्चयामि ह्रीं श्रीं पीठवर्णायै नमः ॐ अर्चयामि ह्रीं श्रीमतिगर्भितायै नमः ॐ अर्चयामि ह्रीं श्रीं मेधोनिष्ठायै नमः ॐ अर्चयामि ह्रीं श्रीं मधुप्रीतायै नमः ॐ अर्चयामि ह्रीं श्रीं बन्ध्यज्ञानसमन्वितायै नमः ॐ अर्चयामि ह्रीं श्रीं दध्यन्नासकहृदयायै नमः ॐ अर्चयामि ह्रीं श्रीं काकिनीरोगधारिण्यै नमः ॐ अर्चयामि ह्रीं श्रीं मूलाधारम्बुजारूढायै नमः ॐ अर्चयामि ह्रीं श्रीं पञ्चवक्त्रायै नमः ॐ अर्चयामि ह्रीं श्रीं मस्तसंसदायै नमः ॐ अर्चयामि ह्रीं श्रीं अंकुशादिप्रहरणायै नमः ॐ अर्चयामि वरदारिन् सेवितायै नमः ॐ अर्चयामि ह्रीं
उद्गोधना शक्ति चित्ताय नमः अर्जयामि ह्रीं श्रीं साखिन्यम्बा स्वरूपिण्ये नमः अर्जयामि ह्रीं श्रीं आज्ञा चक्राब्जनयाय नमः अर्जयामि ह्रीं श्रीं शुक्लवर्णाय नमः अर्जयामि ह्रीं श्रीं षडाननाय नमः अर्जयामि ह्रीं श्रीं मज्जा संस्थाय नमः अर्जयामि ह्रीं श्रीं हंसवदे मुक्तिदग्धे समन्विताय नमः अर्जयामि ॐ ह्रीं श्रीं हरिद्राणैकरसिकाय नमः अर्जयामि ह्रीं श्रीं महाकिनीरूपधारिण्ये नमः अर्जयामि सहद्रतलपरमस्थाय नमः अर्जयामि सवर्णोपशोभिताय नमः अर्जयामि सर्वायुधराय नमः अर्जयामि शुक्लसंस्थिताय नमः अर्जयामि ह्रीं सर्वतोमुख्ये नमः ह्रीं श्रीं सर्वोधनप्रेतचित्ताय नमः अर्जयामि याकिन्यम्बास्वरूपिण्ये नमः अर्जयामि स्वाहाय नमः अर्जयामि सदाय नमः अर्जयामि मत्ये नमः अर्जयामि मेधाय नमः अर्जयामि श्रुत्ये नमः अर्जयामि स्मृत्ये नमः अर्जयामि श्रीमनुत्तमाय नमः अर्जयामि पुण्यकीर्त्यै नमः अर्जयामि पुण्यलभ्याय नमः अर्जयामि पुण्यश्रवणकीर्तनाय नमः अर्जयामि कुलमजार्चिताय नमः अर्जयामि बन्धमोचन्यै नमः अर्जयामि प्रबलालकाय नमः अर्जयामि विमर्शरूपिण्ये नमः अर्जयामि विद्याय नमः अर्जयामि वीरादिजगत्प्रसवे नमः अर्जयामि सर्वव्याधिप्रशमन्ये नमः अर्जयामि ह्रीं श्रीं सर्वमृत्युनिवारिण्ये नमः अर्जयामि ह्रीं श्रीं अग्रगण्याय नमः अर्जयामि ह्रीं श्रीं चिन्त्यरूपाय नमः अर्जयामि ह्रीं श्रीं कलकल्मसनाशिन्ये नमः अर्जयामि ह्रीं श्रीं कात्यायन्ये नमः अर्जयामि ह्रीं श्रीं कालहन्त्रे नमः अर्जयामि ह्रीं श्रीं कमलाक्षिणसेविताय नमः अर्जयामि ह्रीं श्रीं ताम्बूलपूर्तमुख्ये नमः अर्जयामि ह्रीं श्रीं दाढमीकुसुमप्रभाय नमः अर्जयामि ह्रीं श्रीं मृगाक्षे नमः अर्जयामि ह्रीं श्रीं मोहिन्ये नमः अर्जयामि ह्रीं श्रीं मुख्याय नमः अर्जयामि ह्रीं श्रीं मृडान्ये नमः अर्जयामि ह्रीं श्रीं मित्ररूपिण्ये नमः अर्जयामि ह्रीं श्रीं नित्यतृप्ताय नमः अर्जयामि ह्रीं श्रीं भक्तनिधये नमः अर्जयामि ह्रीं श्रीं निहन्त्रे नमः अर्जयामि ह्रीं श्रीं निखिलेश्वर्यै नमः अर्जयामि ह्रीं श्रीं मित्रादिवासनालभ्याय नमः अर्जयामि ह्रीं श्रीं महाप्रलयसाक्षिण्ये नमः अर्जयामि ह्रीं श्रीं पराशक्त्यै नमः अर्जयामि ह्रीं श्रीं प्रज्ञापरानिष्ठाय नमः अर्जयामि ह्रीं श्रीं प्रज्ञानघनरूपिण्ये नमः अर्जयामि ह्रीं श्रीं माध्वीपानलसाय नमः अर्जयामि ह्रीं श्रीं मत्ताय नमः अर्जयामि ह्रीं श्रीं मातृकावर्णरूपिण्ये नमः अर्जयामि ह्रीं श्रीं महाकैलासनिलयाय नमः अर्जयामि ह्रीं श्रीं मृडालमृदोल्लताय नमः अर्जयामि ह्रीं श्रीं महनीयाय नमः अर्जयामि ह्रीं श्रीं महामूर्त्यै नमः अर्जयामि श्रीं महासाम्राज्यशालिन्ये नमः अर्जयामि आत्मविद्याय नमः अर्जयामि महाविद्याय नमः अर्जयामि श्रीं कामसेविताय नमः अर्जयामि श्रीं षड्सहस्राक्षरविद्याय नमः अर्जयामि श्रीं त्रिकूटाय नमः अर्जयामि श्रीं कामकोटिकाय नमः अर्जयामि श्रीं कटाक्षि किङ्करीभूत कमलाकोटिसेविताय नमः अर्जयामि श्रीं शिरस्थिताय नमः अर्जयामि श्रीं चन्द्रनिभाय नमः अर्जयामि श्रीं भालस्थाय नमः अर्जयामि श्रीं इन्द्रधनुप्रभाय नमः अर्जयामि श्रीं हृदयस्थाय नमः अर्जयामि श्रीं हृदयप्रख्याय नमः अर्जयामि श्रीं त्रिकोणान्तरदीपिकाय नमः अर्जयामि श्रीं दक्षायण्ये नमः अर्जयामि श्रीं दैत्यहन्त्रे नमः अर्जयामि ह्रीं दक्षयज्ञविनाशिन्यै नमः अर्जयामि अर्चयामि ऐं ह्रीं श्रीं धरान्दोले दीर्घाक्षै नमः अर्जयामि ऐं ह्रीं श्रीं धरासोज्ज्वलन्मुख्यै नमः अर्जयामि ह्रीं श्रीं गुरुमूर्तये नमः अर्जयामि ह्रीं श्रीं गुणनिधये नमः अर्जयामि ह्रीं श्रीं गोमात्रे नमः अर्जयामि ह्रीं श्रीं गोजन्मभूये नमः अर्जयामि ह्रीं श्रीं देवेस्यै नमः अर्जयामि ह्रीं श्रीं दण्डितस्थाय नमः अर्जयामि ह्रीं श्रीं धाराकाशरूपिण्ये नमः अर्जयामि ह्रीं श्रीं प्रथमन्मुख्याकान्तातिथिमण्डलपूजितायै नमः अर्जयामि ह्रीं श्रीं कलात्मिकायै नमः अर्जयामि ह्रीं श्रीं कलानाथायै नमः अर्जयामि ह्रीं श्रीं काव्यालापविनोदिन्ये नमः अर्जयामि ह्रीं श्रीं चिचामरणमावाणी सभ्यदक्षिणसेवितायै नमः अर्जयामि ह्रीं श्रीं आदिशक्त्यै नमः अर्जयामि ह्रीं श्रीं रमणीयायै नमः अर्जयामि ह्रीं श्रीं आत्मने नमः अर्जयामि ह्रीं श्रीं परमायै नमः अर्जयामि ह्रीं श्रीं पावनाकृतये नमः अर्जयामि ह्रीं श्रीं अनेककोटिब्रह्माण्डजनन्ये नमः अर्जयामि ह्रीं श्रीं दिव्यविग्रहायै नमः अर्जयामि ह्रीं श्रीं क्लींकार्यै नमः अर्जयामि ह्रीं श्रीं केवलायै नमः अर्जयामि ह्रीं श्रीं गुह्यायै नमः अर्जयामि
अर्जयामि ह्रीं श्रीं कैवल्यपददायिन्ये नमः अर्जयामि ह्रीं श्रीं त्रिपुरायै नमः अर्जयामि ह्रीं श्रीं त्रिद्वन्द्यायै नमः अर्जयामि ह्रीं श्रीं त्रिमूर्त्यै नमः अर्जयामि ह्रीं श्रीं त्रिदशेश्वर्यै नमः अर्जयामि ह्रीं श्रीं त्रिक्षर्यै नमः अर्जयामि ह्रीं श्रीं दिव्यगन्धाढ्यायै नमः अर्जयामि ह्रीं श्रीं सिन्दूरतिलकाञ्चितायै नमः अर्जयामि ह्रीं श्रीं उमाशक्त्यै नमः अर्जयामि ह्रीं श्रीं शैलेन्द्रतनयायै नमः अर्जयामि ह्रीं श्रीं गौर्यै नमः अर्जयामि ह्रीं श्रीं गन्धर्वसेवितायै नमः अर्जयामि ह्रीं श्रीं पुरातनायै नमः अर्जयामि ह्रीं श्रीं पूज्यायै नमः अर्जयामि पुष्करायै नमः अर्जयामि ह्रीं श्रीं पुष्करेक्षणायै नमः अर्जयामि ह्रीं श्रीं परस्मै ज्योतिषे नमः अर्जयामि ह्रीं श्रीं परस्मै धाम्ने नमः अर्जयामि ह्रीं श्रीं परमाणवे नमः अर्जयामि ह्रीं श्रीं परात्परायै नमः अर्जयामि ह्रीं श्रीं पाशहस्तायै नमः अर्जयामि ह्रीं श्रीं पाशान्त्रे नमः अर्जयामि ह्रीं श्रीं परमन्त्रविभेदिन्ये नमः अर्जयामि ह्रीं श्रीं मूर्तायै नमः अर्जयामि ह्रीं श्रीं अमूर्तायै नमः अर्जयामि ह्रीं श्रीं अनित्यतृप्तायै नमः अर्जयामि ह्रीं श्रीं मुनिमानसंसिकायै नमः अर्जयामि ह्रीं श्रीं सत्यव्रतायै नमः अर्जयामि ह्रीं श्रीं सत्यरूपायै नमः अर्जयामि ह्रीं श्रीं सर्वन्तर्यामिन्ये नमः अर्जयामि ह्रीं श्रीं सत्ये नमः अर्जयामि श्रीं ब्रह्माण्डे नमः अर्जयामि श्रीं ब्रह्मधनन्ये नमः अर्जयामि श्रीं बहुरूपाय नमः अर्जयामि श्रीं बुधार्चिताय नमः अर्जयामि ह्रीं श्रीं प्रसवत्यै नमः अर्जयामि ह्रीं श्रीं प्रचण्डायै नमः अर्जयामि ह्रीं श्रीं आज्ञायै नमः अर्जयामि ह्रीं श्रीं प्रतिष्ठायै नमः अर्जयामि ह्रीं श्रीं प्रकटाकृतये नमः अर्जयामि ह्रीं श्रीं प्राणेश्वर्यै नमः अर्जयामि ह्रीं श्रीं प्राणदात्रे नमः अर्जयामि ह्रीं श्रीं पञ्चाशत्पीठरूपिण्ये नमः अर्जयामि ह्रीं श्रीं शृङ्खलायै नमः अर्जयामि ह्रीं श्रीं विभक्तस्थायै नमः अर्जयामि ह्रीं श्रीं वीरमात्रे नमः अर्जयामि ह्रीं श्रीं बृहत्पुरुषवे नमः अर्जयामि ह्रीं श्रीं मुकुन्दाय नमः अर्जयामि ह्रीं श्रीं मुक्तनिलयाय नमः अर्जयामि ह्रीं श्रीं मूलविग्रहरूपिण्ये नमः अर्जयामि ह्रीं श्रीं भावज्ञायै नमः अर्जयामि ह्रीं श्रीं भवरोगघ्ने नमः अर्जयामि ह्रीं श्रीं भवचक्रप्रवर्तिन्ये नमः अर्जयामि ह्रीं श्रीं चन्द्रसाराय नमः अर्जयामि ह्रीं श्रीं सहस्रसाराय नमः अर्जयामि ह्रीं श्रीं मन्त्रसाराय नमः अर्जयामि ह्रीं श्रीं तलोदर्यै नमः अर्जयामि ह्रीं श्रीं उदारकीर्ताय नमः अर्जयामि ह्रीं श्रीं उद्दानवैभवाय नमः अर्जयामि ह्रीं श्रीं वर्णरूपिण्ये नमः अर्जयामि ह्रीं श्रीं जन्ममृत्युजरातप्तजनविश्रान्तदायिन्ये नमः अर्जयामि ह्रीं श्रीं सर्वोपनिषदुद्गष्टाय नमः अर्जयामि ह्रीं श्रीं शान्त्यातीताय नमः अर्जयामि ह्रीं श्रीं कलात्मिकायै नमः अर्जयामि ह्रीं श्रीं गम्भीरायै नमः अर्जयामि ह्रीं श्रीं गगनान्तस्थायै नमः अर्जयामि ह्रीं श्रीं गर्वितायै नमः अर्जयामि ह्रीं श्रीं गानलोलुपाय नमः अर्जयामि ह्रीं श्रीं कल्पनारहितायै नमः अर्जयामि ह्रीं श्रीं काष्ठायै नमः अर्जयामि ह्रीं श्रीं अकान्तायै नमः अर्जयामि ह्रीं श्रीं कान्तार्थविग्रहायै नमः अर्जयामि ह्रीं श्रीं कार्यकारणनिर्मुक्तायै नमः अर्जयामि ह्रीं श्रीं कामकेलितरङ्गितायै नमः अर्जयामि ह्रीं श्रीं कनकताटङ्कायै नमः अर्जयामि ह्रीं श्रीं लीलाविग्रहधारिण्ये नमः अर्जयामि ह्रीं श्रीं मजायै नमः अर्जयामि ह्रीं श्रीं च विनिर्मुक्तायै नमः अर्जयामि ह्रीं श्रीं मुग्धायै नमः अर्जयामि ह्रीं श्रीं चित्तप्रसादिन्ये नमः अर्जयामि ह्रीं श्रीं अन्तरगुणसमाराध्याय नमः अर्जयामि ह्रीं श्रीं भैर्मुक्तदुर्लभाय नमः अर्जयामि ह्रीं श्रीं त्रियै नमः अर्जयामि ह्रीं श्रीं त्रिवर्गनिलयाय नमः अर्जयामि ह्रीं श्रीं त्रस्साय नमः अर्जयामि ह्रीं श्रीं त्रिपुरमालिन्ये नमः अर्जयामि ह्रीं श्रीं निरामयाय नमः अर्जयामि ह्रीं श्रीं निरालम्बाय नमः अर्जयामि ह्रीं श्रीं स्वात्मारामाय नमः अर्जयामि ह्रीं श्रीं सुरासृत्यै नमः अर्जयामि ह्रीं श्रीं संसारपङ्गनिर्मग्नसमुद्धरणपण्डिताय नमः अर्जयामि ह्रीं श्रीं यज्ञप्रियाय नमः अर्जयामि ह्रीं श्रीं यज्ञकर्त्रे नमः अर्जयामि ह्रीं श्रीं यजमानस्वरूपिण्ये नमः अर्जयामि ह्रीं श्रीं धर्माधाराय नमः अर्जयामि ह्रीं श्रीं धनाध्यक्षाय नमः अर्जयामि ह्रीं श्रीं धनधान्यविवर्धिन्ये नमः अर्जयामि ह्रीं श्रीं विप्रप्रियाय नमः अर्जयामि ह्रीं श्रीं विप्ररूपाय नमः अर्जयामि ह्रीं श्रीं विश्वभ्रमणकारिण्ये नमः अर्जयामि ह्रीं श्रीं विश्वग्रासाय नमः अर्जयामि ह्रीं श्रीं विद्युमाभाय नमः अर्जयामि ह्रीं श्रीं वैष्णव्यै नमः अर्जयामि ह्रीं श्रीं विष्णुरूपिण्ये नमः अर्जयामि ह्रीं श्रीं मनोनये नमः अर्जयामि ह्रीं श्रीं योनिनिलयाय नमः अर्जयामि ह्रीं श्रीं कूटस्थाय नमः अर्जयामि ह्रीं श्रीं कूलरूपिण्ये नमः अर्जयामि ह्रीं श्रीं वीरगोष्ठीप्रियाय नमः अर्जयामि ह्रीं श्रीं वीराय नमः अर्जयामि ह्रीं श्रीं निष्कर्म्याय नमः अर्जयामि ह्रीं श्रीं नादरूपिण्ये नमः अर्जयामि ह्रीं श्रीं विज्ञानकरणाय नमः
नमः अर्चयामि ऐं ह्रीं श्रीं कल्याय नमः अर्चयामि ऐं ह्रीं श्रीं विदग्धाय नमः अर्चयामि ऐं ह्रीं श्रीं वेन्दवासनाय नमः अर्चयामि ॐ ऐं ह्रीं श्रीं तत्त्वारिकाय नमः अर्चयामि ऐं ह्रीं श्रीं तत्त्वमर्थध्रुवपुण्याय नमः अर्चयामि मात्रा में चढ़ाइए अभी 100 बचा है ओम ऐं ह्रीं श्रीं सामगानप्रियाय नमः अर्चयामि ऐं ह्रीं श्रीं सौम्याय नमः अर्चयामि ऐं ह्रीं श्रीं सदाशिवकुटुम्बिन्यै नमः अर्चयामि ऐं ह्रीं श्रीं सदासभ्यमार्गस्थाय नमः अर्चयामि ऐं ह्रीं श्रीं सर्वपदविनिवारिण्यै नमः अर्चयामि ऐं ह्रीं श्रीं स्वस्थाय नमः अर्चयामि ऐं ह्रीं श्रीं स्वभावमधुराय नमः अर्चयामि ऐं ह्रीं श्रीं धीराय नमः अर्चयामि ऐं ह्रीं श्रीं धीरसमर्चिताय नमः अर्चयामि ॐ ऐं ह्रीं श्रीं चैतन्यरसमाराध्यायै नमः अर्चयामि ऐं ह्रीं श्रीं चैतन्यकुसुमप्रियायै नमः अर्चयामि ऐं ह्रीं श्रीं सरोदितायै नमः अर्चयामि ऐं ह्रीं श्रीं धरातुष्टायै नमः अर्चयामि ऐं ह्रीं श्रीं तरुणादित्यपाटलायै नमः अर्चयामि ऐं ह्रीं श्रीं दक्षिणाराध्यायै नमः अर्चयामि ऐं ह्रीं श्रीं धरस्मिन्मुखाम्बुजायै नमः अर्चयामि ऐं ह्रीं श्रीं कौलिनी केवलायै नमः अर्चयामि ऐं ह्रीं श्रीं अनर्घे कैवल्यपदरायिन्ये नमः अर्चयामि ऐं ह्रीं श्रीं स्तोत्रप्रियायै नमः अर्चयामि ऐं ह्रीं श्रीं स्तुतमत्यै नमः अर्चयामि ऐं ह्रीं श्रीं स्तुतसंसर्गवैभवायै नमः अर्चयामि ऐं ह्रीं श्रीं मनस्विन्ये नमः अर्चयामि ॐ ऐं ह्रीं श्रीं मानवत्यै नमः अर्चयामि ऐं ह्रीं श्रीं महेश्यै नमः ऐं अर्चयामि ह्रीं श्रीं मङ्गलाकृतये नमः अर्चयामि ऐं ह्रीं श्रीं विश्वमात्रे नमः अर्चयामि ऐं ह्रीं श्रीं जगद्धात्रे नमः अर्चयामि ऐं ह्रीं श्रीं विशालाक्षे नमः अर्चयामि ऐं ह्रीं श्रीं विरागिण्ये नमः ऐं अर्चयामि ह्रीं श्रीं प्रगल्भाय नमः ऐं अर्चयामि ह्रीं श्रीं परमोदाराय नमः ऐं अर्चयामि ह्रीं श्रीं परामोदाय नमः ऐं अर्चयामि ह्रीं श्रीं मनोमय्ये नमः अर्चयामि ऐं ह्रीं श्रीं परामोदाय नमः ऐं अर्चयामि ह्रीं श्रीं व्योमकेश्ये नमः ऐं अर्चयामि ह्रीं श्रीं विमानस्थाय नमः ऐं अर्चयामि ह्रीं श्रीं भद्रण्ये नमः ऐं अर्चयामि ह्रीं श्रीं वामकेश्वर्ये नमः अर्चयामि ऐं ह्रीं श्रीं पञ्चगप्रियाय नमः अर्चयामि ऐं ह्रीं श्रीं पञ्चप्रेतमञ्चादिसायिन्ये नमः ऐं अर्चयामि ह्रीं श्रीं पञ्चम्ये नमः ऐं अर्चयामि ह्रीं श्रीं पञ्चभूतेश्ये नमः ऐं अर्चयामि ह्रीं श्रीं पञ्चसङ्ख्योपचारिण्ये नमः ऐं अर्चयामि ह्रीं श्रीं शाश्वत्यै नमः ऐं अर्चयामि ह्रीं श्रीं शाश्वतेश्वर्याय नमः ऐं अर्चयामि ह्रीं श्रीं धर्मदाय नमः ऐं अर्चयामि ह्रीं श्रीं सम्भमोहिन्ये नमः ऐं अर्चयामि ह्रीं श्रीं धरायै नमः ऐं अर्चयामि ह्रीं श्रीं धरासुताय नमः ऐं अर्चयामि ह्रीं श्रीं धन्याय नमः ऐं अर्चयामि ह्रीं श्रीं धर्मण्ये नमः ऐं अर्चयामि ह्रीं श्रीं धर्मवर्धिन्ये नमः ऐं अर्चयामि ह्रीं श्रीं लोकातीताय नमः ऐं अर्चयामि ह्रीं श्रीं गुणातीताय नमः ऐं अर्चयामि ह्रीं श्रीं सर्वातीताय नमः ऐं अर्चयामि ह्रीं श्रीं समात्मिकाय नमः ऐं अर्चयामि ह्रीं श्रीं बन्धुकुसुमप्रख्याय नमः ऐं अर्चयामि ह्रीं श्रीं बालाय नमः ऐं अर्चयामि ह्रीं श्रीं लीलाविनोदिन्ये नमः ऐं अर्चयामि ह्रीं श्रीं सुमङ्गल्ये नमः ऐं अर्चयामि ह्रीं श्रीं सुखकर्ये नमः ऐं अर्चयामि ह्रीं श्रीं सुवेशाढ्याय नमः ऐं अर्चयामि ह्रीं श्रीं सुवासिन्ये नमः ऐं अर्चयामि ह्रीं श्रीं सुवासिन्यर्चनप्रीताय नमः ऐं अर्चयामि ह्रीं श्रीं आशोभनाय नमः ऐं अर्चयामि ह्रीं श्रीं शुद्धमानसाय नमः ऐं अर्चयामि ह्रीं श्रीं बिन्दुतर्पणसन्तुष्टाय नमः ऐं अर्चयामि ह्रीं श्रीं पूर्वजाय नमः ऐं अर्चयामि ह्रीं श्रीं त्रिगुणाम्बिकाय नमः ऐं अर्चयामि ह्रीं श्रीं दशमुद्रासमाराध्याय नमः ऐं अर्चयामि ह्रीं श्रीं त्रिपुराश्रीवशङ्कर्यै नमः ऐं अर्चयामि ह्रीं श्रीं ज्ञानमुद्रायै नमः ऐं अर्चयामि ह्रीं श्रीं ज्ञानगम्याय नमः ऐं अर्चयामि ह्रीं श्रीं ज्ञानगेयस्वरूपिण्ये नमः ऐं अर्चयामि ह्रीं श्रीं योनिमुद्राय नमः ऐं अर्चयामि ह्रीं श्रीं त्रिखण्डेश्यै नमः ऐं अर्चयामि ह्रीं श्रीं त्रिगुणाय नमः ऐं अर्चयामि ह्रीं श्रीं अम्बायै नमः ऐं अर्चयामि ह्रीं श्रीं त्रिकोणगाय नमः ऐं अर्चयामि ह्रीं श्रीं अनघाय नमः ऐं अर्चयामि ह्रीं श्रीं अद्भुतचारित्राय नमः ऐं अर्चयामि ह्रीं श्रीं वाञ्छितार्थप्रदायिन्ये नमः ऐं अर्चयामि ह्रीं श्रीं अभ्यासादिशज्ञाताय नमः ऐं अर्चयामि ह्रीं श्रीं षड्द्वातीतरूपिण्ये नमः ऐं अर्चयामि ह्रीं श्रीं अव्याजकरुणामूर्तये नमः ऐं अर्चयामि ह्रीं श्रीं अज्ञानध्वान्तदीपिकाय नमः ऐं अर्चयामि ह्रीं श्रीं आबालगोपविदिताय नमः ऐं अर्चयामि ह्रीं श्रीं सर्वानुलङ्घशासनाय नमः ऐं अर्चयामि ह्रीं श्रीं चक्रराजनिलयाय नमः ऐं अर्चयामि ह्रीं श्रीं श्रीमत्त्रिपुरसुन्दर्यै नमः ऐं अर्चयामि ह्रीं श्रीं श्रीशिवायै नमः ऐं अर्चयामि ह्रीं श्रीं शिवशक्त्यैकरूपिण्यै नमः ऐं अर्चयामि ह्रीं श्रीं ललिताम्बिकायै नमः अर्चयामि अर्चयामि गन्धाढ्यो गन्धोत्तमः आग्नेयः सर्वदेवानां धूपोऽयं प्रतिगृह्यताम् धूपम् आघ्रापयामि ॐ धूरसि धूर्वधूर्वन्तं धूर्वतञ्जोष्मान् धूर्वतितं धूर्वयं वयं धूर्वामहादेवानामसि वह्नितमगुं सुस्नितमम् अप्रितमं जुष्टदिं देवहूतमं
ओम भूर्भुवः स्वः प्रत्यक्षदीपं संदर्शयामि चंद्रमा मनसो जातचक्षुः सूर्यो अजायत श्रोत्राद्वायुश्च प्राणश्च मुखादग्निरजायत प्रत्यक्षदीपं संदर्शयामि हस्तौ प्रक्षाल्य नैवेद्यं ह्यों मानाभ्यासीतं तर्चं शेषणोद्योः समवर्तत तद्भ्यामो मृदुसा श्रोत्रान् तथा लोकान् अकल्पयन् नैवेद्यं निवेदयामि करोद्वर्तनार्थे चन्दनम् आप करो भवानी जाओ ओम अग्गुं सुनाते अग्गुं सोहो प्रत्यतां परुखा परुः गन्धस्ते सोममोतु मदाय रसो अच्युतः करोद्वर्तनार्थे चन्दनं समर्पयामि ऋतुफलं निवेदयामि भगवान को ऋतुफल चढ़ाइए भगवती को हरि ओम इदं फलं मया देव स्थापितं प्रतस्तव तेन मे सफलावाप्तिर्भवेर्जन्मनि जन्मनि ऋतुफलानि समर्पयामि ऋतुफलान्ते द्रव्य दक्षिणां निवेदयामि यथाशक्ति जो भी आपकी इच्छा हो वो दक्षिणा अर्पण कर दीजिए हरि ओम मा व्रतेन दीक्षामाप्नोति दीक्षायाप्नोति दक्षिणां दक्षिणा श्रद्धामाप्नोति श्रद्धया सत्यमाप्यते हिरण्यद्रव्य दक्षिणां समर्पयामि आरार्तिक्यं निवेदयामि हरि ओम कर्पूरगौरं करुणावतारं संसारसारं भुजगेन्द्रहारं सदा वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि त्वमेव माता च पिता त्वमेव त्वमेव बन्धु च सखा त्वमेव त्वमेव विद्या द्रविणं त्वमेव त्वमेव सर्वं मम देव ॐ ज्ञानिनामपि चेतांसि देवी भगवती सा बलादाकृस्य मोहाय महामाया प्रयच्छति दुर्गे स्मृता हरति भीष्मते त्यजन्तो स्वस्थे स्मृता मतिमतीव शुभां ददासि दारिद्र्य दुःख भयहारिणि का त्वदन्या सर्वोपकारकरणाय सदार्धचित्ता सर्वोपकारकरणाय सदार्धचित्ता सर्वमङ्गलमङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोस्तुते शरणागत दीनार्थ परित्राणपरायणे सर्वस्यार्ति हरे देवी नारायणी नमोस्तुते सर्वस्वरूपे सर्वेशे सर्वशक्ति समन्विते भयेभ्यस्त्राहिनो देवी दुर्गे देवी नमोस्तुते जयन्ती मंगलाकाली भद्रकाली कपालिनी दुर्गा क्षमा शिवा धात्री स्वाहा स्वधा नमोस्तुते आरार्तिक्यं समर्पयामि अथ मन्त्रपुष्पाञ्जलिः नाना सुगन्धपुष्पाणि यथा कालोद्भवानि च पुष्पाञ्जलिर्मया दत्तं गृहाणां परमेश्वरीं सेवन्तिका बकुलचम्पकपाटलब्धे पुन्नागजादिकरवीररसालपुष्पै बिल्वप्रबालतुलसीदलमञ्जरीभिः तां पूजयामि जगदीश्वर मे प्रसीद ॐ भूर्भुवः स्वः भगवत्यै नमः महालक्ष्म्यै नमः त्रिपुरसुन्दर्यै नमः मन्त्रपुष्पाञ्जलिं समर्पयामि अथ प्रार्थनां निवेदयामि हाथ जोड़ करके प्रार्थना करनी है भगवती से न मंत्रं नो यन्त्रं तदपि च न जाने स्तुतिमहो न जाने मुद्रास्ते न चाह्वानं ध्यानं तदपि च न जाने स्तुतिकथा न जाने मुद्रास्ते तदपि च न जाने विलपनं परं जाने नाथस् त्वदनुसरणं क्लेशहरणं
परं जाने मातः तदनुसरणं क्लेशहरणं। प्रार्थना पूर्वक नमस्कारान् निवेदयामि। ओम नमः पार्वती पते हर हर महादेव शंभो। नव दुर्गा महारानी की जय। अटल छत्र की जय। सत्या संतु यजमानस्य कामाः।